ફોટો વ્યવસ્થિત લેવડાવી લો, બધા ઉભા રહી. स्वाहा ओम ऐं ह्रीं क्लीं कमलवत्यै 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 स्वाहा क्लीं कमलवत्यै स्वाहा ओम ऐं ह्रीं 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 क्लीं चामुण्डवत्यै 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 स्वाहा ओम ऐं ह्रीं क्लीं ओम ऐं ह्रीं क्लीं चामुण्डवत्यै स्वाहा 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 ક્લીમ ચામુંડવત્यै સ્વાહા. બે હાથ જોડી માતાજીને પગે લાગી અને ઊભા થઈને સામે જે તમારે દક્ષિણા મૂકવી હોય એ મૂકી દો.